सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्। पुरुष एवेद्गुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानः यदन्नेनातिरोहति। एतावानस्य महिमा अतो जायागुंश्च पुरुषः। पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि। त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येहा भवात् पुनः। ततो विश्वं व्यक्रामत् शासनानशनेऽभि। तस्माद्विराड जायत विराजो अधि पुरुषः। स जातो अत्यरिच्यत।